अद्य पुण्यपत्तने देहू रोड देहू मार्ग इति स्थाने आलय तिरुप्पनिकुळा इति ट्रस्ट अस्ति। तेषां श्री सुब्रह्मण्य स्वामी मन्दिरे अहं दर्शनं कृतवान्। अत्र मन्दिरे सुब्रह्मण्य स्वामी तस्य पत्न्यौ वल्ली देवयानी ताभ्यां सह एव अत्र भावः। मन्दिरे तु अन्यप्रतिष्ठाः अपि सन्ति। चन्द्रमौलीश्वरः, शिवः पार्वत्या सह, बालाजी भगवान् पद्मावती देव्या सह, हनुमतः, गणपतेः, नवग्रहाः, शिर्डी साईबाबा तस्यापि प्रतिष्ठा अत्र अस्ति एव। एतादृशं बहु सुन्दरमन्दिरं गिरेः उपरि एव। अद्य तैपूयमहोत्सवदिनमेव, अतः बृहत् महान् सम्मर्दः अस्ति एव मन्दिरे। सायङ्काले एव अहम् आगतवान्। मकरमासस्य पूयं दिने, इत्युक्ते ताय्मासस्य पूयं दिने, तैपूसम् इति अपि जनाः वदन्ति एव। मन्दिरस्य आरम्भः 1975 मध्ये अभवत्। 1976 द्वारका शारदापीठस्य शङ्कराचार्येण पूजां ते कृतवन्तः। तदनन्तरं 1986 मध्ये कुम्भाभिषेकम् अभवत्। कार्तिकेयस्वामिनः सुवर्णरथस्य महाकुम्भाभिषेकं 1986 मध्ये अत्र काञ्ची शङ्कराचार्येण, काञ्ची कामकोटिपीठस्य शङ्कराचार्येण कृतं। तदपि अत्र लिखितमस्ति। 1975 आरभ्य केवलं छायाचित्रम् उपयुज्य अत्र पूजाकार्यक्रमाणाम् आरम्भः जातः। तदनन्तरं 11 वर्षस्य अनन्तरं मन्दिरस्य पूर्णनिर्माणम् अभवत्। मम प्रथमवारमेव अत्र दर्शनम् अभवत्। सन्त तुकाराम् इति मराठीजनानां महान् ज्ञानी आसीत्। सः अत्र आगत्य मन्दिरस्य प्राङ्गणे, तस्मिन् काले मन्दिरं नासीत्, बहुवर्षपूर्वमेव सः अत्र अभङ्गगीतानि गीतवान् इति अपि जनाः इदानीं विश्वासं कुर्वन्ति। देहू रोड इति स्थाने एव स्वामी अय्यप्पन् मन्दिरम् अपि अस्ति एव। एतत्तु मिलिट्रि एरिया। पळनीमध्ये यथा मुरुगन् स्वामिनः मन्दिरमस्ति, तादृश्यां मातृकायामेव अत्रापि पुण्यपत्तने
स्वामिनः मुरुगनस्य मन्दिरम् अस्ति।